वर्तते कामकारतः न सिद्धिमवाप्नोति न सुखं न गतिम् यः शास्त्रविधिम् उत्सृज्य वर्तते कामकारतः न

न सिद्धिमवाप्नोति न सुखन्न पराङ् गतिम् न सुखन्न पराङ्गतिम् यः शास्त्रविधिमुत्सृज्य वर्तते कामकारतः यशास्त्रविधिमुत्सृज्य वर्तते कामकारतः न सिद्धिमवाप्नोति न सुखन्न पराङ् गतिम् न स सिद्धिमवाप्नोति न सुखन्नपराङ्गतिम् यशास्त्रविधिमत्सृज्य वर्तते कामकारतः न सिद्धिमवाप्नोति न सुखन्नपराङ्गतिम् यशास्त्रविधिमुत्सृज्य वर्तते कामकारतः न सिद्धिमवाप्नोति न सुखन्न पराङ्गतिम्